उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयूधरां जपवटीं विद्यामभीतिं वरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्भक्तारविन्दश्रियं देवीं बद्धहिमांशुरत्नमुकुटां वन्दे रविन्दस्थिताम्। ॐ ऋषिरुवाच निकन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमथाम्बिकां स देवीं शरवर्षेण वपर्षसमरेसुरः यथा मेरुगिरिशृङ्गं तोयवर्षेण तूयदः तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारञ्चैव वाजिनाम् चिच्छेद च धनुः सद्यो ध्वजं चातिसमुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमाशुकैः। ॐ सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावततां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पफालनृपनन्दन ततो जग्राहशूलं स कोपादरुणलोचनः चिक्षेप च ततस्तस्तु भद्रकाल्यां महासुरः जाज्जल्यमानं तेजोभिरविबिम्बविवाम्बरात् दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तेन तच्छतधानीतं शूलं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगामगजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिकाद्रुतं हुङ्काराभिहतां भूमौ पातजामास निष्प्रभाम् भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरशूलं बाणैस्तदपि साच्छिनत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान्महीङ्गतौ ययुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोद्धतं बाष्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्यमुग्रवीर्यं च तथैव च महाकनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरे बिडालस्यासि नाकाजात् पातजामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्येयमक्षयम् एवं सञ्क्षीयमाणे तु सुसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासजामास तान् गणान् कांश्चित्तुण्डप्रहारेण कुरक्षेपैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिदपरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातजामास भूतले निपात्य प्रमथानीकमभ्यधावतसोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः खुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चांश्चिक्षेप च ननाद च वेगभ्रमणविक्षुण्णा मही तस्य व्यशीर्यत लाङ्गूलेन हतश्चाब्धिः प्लावयामास सर्वतः धुतशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्घनाः श्वासानिलास्ताः शतशो निपेतुर्नभसोचलाः इति क्रोधसमाध्मातमापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् साक्षिप्त्वा तस्य वैपाशं तं बबन्धमहासुरं तत्याजमाहिषं रूपं सोऽपि बद्धो महामृधे ततः सिंहो भवत्सद्यो यावत्तस्याम्बिका शिरः छिनत्ति तावत्पुरुषः खड्गपाणिरदृश्यत तत एवाशपुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तञ्च कर्ष जगर्ज च
कर्षतस्तु करं देवी खड्गेन निरकृन्दत। ततो महासुरो भूयो माहिषं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरम्। ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमं पपौ पुनः पुनश्चैव जहासारुणलोचना। ननर्द चासुरस्सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान्। सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः उवाच तं वतोद्धूतमुखरागाकुलाक्षरम्। देव्युवाच गर्ज गर्ज क्षणं मूढमधु यावत् पिबाम्यहं मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः। ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढातं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत्। ततः सोऽपि पदाक्रान्तस्तया निजमुखात्तदा अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः। अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्छित्त्वा निपातितः। ततो हाहाकृतं सर्वं दैत्यसैन्यन्ननाशतत्। प्रहर्षं च परं जग्मुः सकला देवतागणाः। तुष्टुवुस्तां सुरादेवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरोगणाः। ॐ स्वस्ति। श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवीमाहात्म्ये तृतीयः मूकाम्बार्पणम् अस्तु। जगज्जनन्यै श्रीसच्चिदानन्दस्वरूपिण्यै नमः। ॐ कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीन्द्रनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुवुप्रणतिनं रशिरोधरां सा वाग्भिः प्रहर्षपुलकोद्गमचारुदेहाः। देव्या जजाततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नतः स्म विदधातु शुभानि सा नः। यस्याः प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु। या श्रीस्वयं सुकृतिनां भुवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सदाङ्कुलजनप्रभवस्य लज्जा तान्त्वान्नता स्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपमचिन्त्यमेतत् किञ्चातिवीर्यमसुरक्षयकारि भूरि किञ्चाहवेषु चरितानि तवातियानि सर्वेषु देव्यसुरदेवगणादिकेषु। हेतुः समस्तजगतां त्रिगुणापि दोषैः न ज्ञायसे हरिहरादिभिरप्यपार। सर्वाश्रयाखिलमिदं जगदंशभूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्या। यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहासि वै पितृगणस्य च तृप्तिहेतुः उच्चार्यसे त्वमत एव जनैः स्वधा च। या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैः विद्यासि सा भगवती परमा हि देवी। शब्दात्मिका सुविमलर्घ्यजुषान्निधानम् उद्गीतरम्यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्तासि सर्वजगतां परमार्तिहन्त्री। मेधासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीकैटभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा। ईषत्सहासममलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण। दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालम् उद्यच्छ शङ्खसदृशच्छवियन्न सद्यः प्राणान् मुमोच महिषस्तदतीव चित्रं
कैर्जीव्यते हि कुपितन्तकदर्शनेन। देवि प्रसीद परमा भवती भवाय, सद्यो विनाशयसि को भवती कुलानि। विज्ञातमेतदधुनैव यदस्तमेतं, नीतं बलं सुविफलं महिषासुरस्य। ते सम्मता जनपदेषु धनानि तेषां, तेषां यशांसि न च सीदति बन्धुवर्गः। धन्यास्त एव निभृतात्मजभृत्यदाराः, येषां सदाभ्युदयदा भवती प्रसन्ना। धर्म्याणि देवि सकलानि सदैव कर्माण्यत्यादृतः प्रतिदिनं सुकृती करोति। स्वर्गं प्रयाति च ततो भवती प्रसादात्, लोकद्वयेऽपि फलदा ननु देवि तेन। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः, स्वस्थै स्मृता मतिमतेव शुभान् ददासि। दारिद्र्य दुःखभयहारिणि का त्वदन्या, सर्वोपकारकरणाय सदार्द्रचित्ता। एभिर्हतैर्जगदुपैतु सुखं तथैते, कुर्वन्तु नाम नरकाय च राजपापम्। सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु, मत्वेति नूनमहितान्विनिहंसि देवी। दृष्ट्वैव किं न भवती प्रकरोति भस्म, सर्वासुरानरिषु यत् प्रहिणोषि शस्त्रं। लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूताः, इत्थं मतिर्भवति तेषु हितेषु साध्वी। खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः, शूलाग्रकान्तिनिवहेन दृशोऽसुराणां। यन्नागता विलयवंशुमदिन्दुखण्डयोग्याननं, तव विलोकयतान्तदेतत्। दुर्वृत्तवृत्तशमनं तव देवि शीलं, रूपं तथैतदविचिन्त्यमतुल्यमन्यैः। वीर्यञ्च हन्त्रहृतदेव पराक्रमाणां, वैरिष्वपि प्रकटितैव दयात्वयेत्थम्। केनोपमा भवतु तेस्य पराक्रमस्य, रूपञ्च शत्रुभयकार्यति हारिकुत्र। चित्ते कृपा समरनिष्ठुरता च दृष्टा, त्वय्येव देवि वरदे भुवनत्रयेऽपि। त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं, त्वया समरमूर्धनि तेऽपि हत्वा। नीतादिवं रिपुगणा भयमप्यपास्तम्, अस्माकमुन्मदसुरारिभवन्नमस्ते। शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके, घण्टास्वनेन नः पाहि चापज्यानिस्वनेन च। प्राच्यां रक्ष प्रतीच्याञ्च चण्डिके रक्ष दक्षिणे, भ्रामणेनात्मशूलस्य उत्तरस्यान्तथेश्वरी। सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते, यानि चात्यन्तघोराणि तैरक्षास्मांस्तथा भुवम्। खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके, करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः। ऋषिरुवाच एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः, अर्चिता जगतां धात्रे तथा गन्धानुलेपनैः। भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैः सुधूपिता, प्राह प्रसादसुमुखे समस्तान् प्रणतान् सुरान्। देव्युवाच प्रियतां तेजसा सर्वे यदस्मत्तोऽभिवाञ्छितम्। देवावूचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते, यदयं निहतः शत्रुरस्माकं महिषासुरः। यदि चापि वरो देयस्त्वयास्माकं महेश्वरि, संस्मृता संस्मृता त्वन्नो हिंसीताः परमापदः। यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने, तस्य वित्तर्थिविभवैर्धनदारादिसम्पदाम्। वृद्धये स्मत्प्रसन्ना त्वं भवेथाः सर्वदाम्बिके। ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः, तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप। इत्येतत्कथितं भूपसम्भूता सा यथा पुरा, देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी। पुनश्च गौरी देहात् सा समुद्भूता यथाभवत्, वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः। रक्षणाय च लोकानां देवानामुपकारिणी। तच्छृणुष्व मयाख्यातं यथावत् कथयामि ते। ह्रीं ॐ स्वस्ति श्री मार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवी माहात्म्ये चतुर्थः मूकाम्बार्पणम् अस्तु। जगज्जनन्यै श्रीसच्चिदानन्दस्वरूपिण्यै नमः। ॐ
अथ उत्तमचरितस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरीबीजं सूर्यस्तत्त्वं सामवेदः स्वरूपम् महासरस्वती प्रीत्यर्थे कामार्थे जपे विनियोगः। ॐ ऐं क्लीं सौः अष्टभुजे अमितप्रभे चतुर्विंशल्लोचनमालिनी महासत्त्वगुणे महामाये धूम्रलोचनचण्डमुण्डरक्तबीजनिशुम्भशुम्भासुरमर्दिनि सर्वज्ञत्वकरि महामोहपटलविध्वंसिनि सर्वसौख्यप्रदे भगवति नमः स्वाहा। घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकं हस्ताब्जैर्दधतिं घनान्तविलसत् शीतां च तुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगताम् आधारभूतां महापूर्वाम् अत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। गौरीदेहात् समुत्पन्ना या सात्विकगुणाश्रया साक्षात् सरस्वती प्रोक्ता शुम्भासुरनिबर्हिणी। दधौ चाष्टभुजैर्बाणमुसले शूलचक्रभृत् शङ्खघण्टे लाङ्गलं च कार्मुकं च नराधिप। एषा सम्पूजिता भक्त्या सर्वज्ञत्वं प्रयच्छति। ॐ ह्रां ह्रीं ह्रूं श्रीं क्लीं सर्वजनसम्मोहिन्यै चण्डिकायै नमः। ॐ नमश्चण्डिकायै। ॐ जयत्वं देवि चामुण्डे जयभूतापहारिणि जय सर्वगते देवी कालरात्रि नमोऽस्तु ते। ॐ नमश्चण्डिकायै। ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हृता मतबलाश्रयात् तावेव सूर्यतां तद्वदधिकारं तथैन्दवम् कौबीरमथ याम्यं च चक्राते वरुणस्य च तावेव पवनर्धिं च चक्रतुर्वह्नि कर्म च ततो दीपापि निर्धूता भ्रष्टराज्याः पराजिताः कृताधिकारा त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतान्नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तन्नगेश्वरम् जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुः देवावूचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतस्मताम् रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कूर्म्यै नमो नमः नैऋत्यै भूभृतां लक्ष्मी शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः तमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायीति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै
नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु च भूतेषु सततं तस्यै व्याप्त्यै देव्यै नमो नमः। चितिरूपेण जाग्रत्स्नमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरैः पूर्वमभीष्टसंस्रजा तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभकेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः। या साम्प्रतं चोद्धतदैत्यतापितैरस्माभिरेषा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवाभियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याय यौतो ये जाह्नव्या नृपनन्दना साब्रवीत्तान् सुरान् शुभ्रूर्भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्या समुद्भूताब्रवीच्छिवा। स्तोत्रं ममैतत्क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः। शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका कौशिकेति समस्तेषु ततो लोकेषु गीयते। तस्यां विनिर्गता जान्तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया। ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः।
ताभ्यां शुम्भाय चाख्याता सातीव सुमनोहरा काप्यास्ते स्त्री महाराज भासयन्ती हिमाचलं नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यताञ्चासुरेश्वर स्त्रीरत्नमतिचार्वङ्गी द्योतयन्ती दिशत्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि मयि प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैश्रवाहयः विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतं निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजां छत्रन्ते वारुणङ्गेः काञ्चनस्रावि तिष्ठति यथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदानाम शक्तिरीशत्वया हृता पाशः सलिलराजस्य भ्रातुस्तव परिगृहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यम् अग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भः सतदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान्मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने ताञ्च देवीं ततः प्राह श्लक्ष्णं मधुरया गिरा दूत उवाच देवि दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिलदैत्यारिः स यदाह शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वानुपास्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हृतं देवेन्द्रवाहनं क्षीरोदमथनोद्भूतमश्वरत्नं ममामरैः उच्चैश्रवससंज्ञं तत् प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतान् त्वां देवि लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं मां वा ममानुजं वापि निशुम्भमुरुविक्रमं भज त्वं चञ्चलापाङ्गी रत्नभूतासि वै यतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतत् बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा ययेतं धार्यते जगत् देव्युवाच सत्यमुक्तं त्वजानात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किं त्वत्रयत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयताम् अल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो माञ्जयति सङ्ग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महाबलः मां जित्वा किञ्चिरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्तासि मयिवं त्वं देवि ब्रूहि ममग्रतः त्रैलोक्ये कः पुमांस्तिष्ठेत् अग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवानमय्युधि तिष्ठन्ति सम्मुखे देवि किं पुनस्त्री त्वमेकिका इन्द्राद्याः सकला देवास्तस्थुर्येषान्न संयुगे शुम्भादीनां कथं तेषां स्त्री प्रयास्यसि सम्मुखम् सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षणनिर्धूतगौरवा
मा गमिष्यसि। देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चापि तादृशः किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा। सत्वं गच्छ मयोक्तन्ते यदेतत्सर्वमादृतः तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु यत्। ॐ स्वस्ति। श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवीमाहात्म्ये पञ्चमः मूकाम्बार्पणमस्तु। जगज्जनन्यै श्रीसच्चिदानन्दस्वरूपिण्यै नमः। नागाधीश्वरविष्टरां फणिफणोत्तं सौरुरत्नावली भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडाम्बरां सर्वज्ञैश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ॐ ऋषिरुवाच इत्याकर्ण्यवचो देव्या सदूतो मर्षपूरितः समाचष्टसमागम्य दैत्यराजाय विस्तरात्। तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट्ततः सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनाशुत्वं स्वसैन्यपरिवारितः ताम् आनय बलाद्दुष्टां केशाकर्षणविह्वलाम्। तत्परित्राणदः कश्चिद्यतिवोत्तिष्ठते परः स हन्तव्यो मरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतषष्ट्या सहस्राणामसुराणां द्रुतं ययौ। स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्चैः प्रजाहीति मूलं शुम्भनिशुम्भयोः। न चेत् प्रीत्याद्य भवति मर्धत्तारमुपैष्यति ततो बलान्न याम्येष केशाकर्षणविह्वलान्। देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किन्ते करोम्यहम्। ऋषिरुवाच इत्युक्तः सोऽभ्यथावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्मसा चकाराम्बिका तदा। अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वथैः। ततो धृतसृटः कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्या स्ववाहनः। कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्या चाधरेणान्यान् जघानसमहासुरान्। केषाञ्चित्पाटयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक्। विच्छिन्नबाहुशिरसः कृतास्तेन तथा परि पपौ च रुधिरङ्कोष्ठादन्येषान्धुतकेसरः। क्षणेन तद्बलं सर्वं क्षयन्नेतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना। श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च क्षयितं कृत्स्नं देवी केसरिणा ततः। चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैः बहुभिः परिवारितौ गच्छतं तत्र गत्वा च सा समानीयतां लघु। केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते। शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम्। ॐ स्वस्ति। श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवीमाहात्म्ये षष्ठः मूकाम्बार्पणम् अस्तु। जगज्जनन्यै श्रीसच्चिदानन्दस्वरूपिण्यै नमः। ध्यायेयं रत्नपीठे शुककलपटितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकूद्भासिबालाम्। ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः
चतुरङ्गवलोपीता ययुरभ्युद्यतायुधाः ददृशुस्ते ततो देवीमीषद्धासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः आकृष्टचापासिधरास्तथान्ये तत्समीपगाः ततः कोपं चकारोच्चैरम्बिका तानरीन् प्रति कूपेन चास्या वदनं मषीवर्णमभूत्तदा भ्रुकुटीकुटिलात्तस्य ललाटफलकाद्रुतं कालीकरालवदना विनिष्कान्तासि पाशिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्मपरीधाना शुष्कवांसादिभैरवा अतिविस्तारवदना जिह्वा ललनभीषणा निमग्ना रक्तनयना नादा पूरिततिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् पार्ष्णिग्राहाङ्कुशग्राहयोधघण्टासमन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरकैरथं सारथिना सह निक्षिप्य वक्त्रे दशनैः चर्वयन्त्यतिभैरवम् एकं जग्राहकेशेषु ग्रीवाजामथ चापरं पादीनाक्रम्य चैपान्यमुरसान्यमपोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनां ममर्दा भक्षयच्चान्यानन्यांश्चात्ताडयन्तदा असिनानि हताः केचित् खट्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वमसुराणां निपातितं दृष्ट्वा चण्डोऽभितुद्रावताङ्कालीमतिभीषणां शरवर्षैर्महाभीमैर्भीमाक्षीन्तां महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रजः तानि चक्राण्यनेकानि विषबाणानि तन्मुखं वपुर्यथार्कबिम्बानि सुबहूनि घनोदरं ततो जहासातिरुषा भीमं भैरवनादिनी कालीकरालवदना दुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमथावता गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत् अथ मुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डं निपातितं तमप्यपातयद्भूमौ सा खड्गाभिहतं मृषा अथ शेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहावीर्यं दिशो भेजे भजातुरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहासमिश्रमभ्येत्य चण्डिकां मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिरुवाच तापानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावचः यस्माच्चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि। ॐ स्वस्ति। श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवी माहात्म्ये सप्तमः मूकाम्बार्पणम् अस्तु। जगज्जनन्यै श्रीसच्चिदानन्दस्वरूपिण्यै नमः। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुश बाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानी। ॐ ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः ततः कोपपराधीनचेता शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुराशीतिर्निर्यान्तु स्वबलैर्वृताः कोटिवीर्याणि पञ्चाशदसुराणाङ्कुलानि वै शतङ्कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालका दौर्हृदामौर्वाः कालिकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासरः
निर्जगाम महासैन्यसहस्रैर्बहुभिरवृतः आजान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं ज्यास्वनैः पूरयामास धरणी गगनान्तरं ततः सिंहो महानादम् अतीव कृतवान् नृप घण्टास्वनेन तान्नादानम्बिका चोपबृंहयत् धनुर्ज्या सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानन तन्निनादमुपश्रुत्य दैत्यसैन्यैः चतुर्दिशं देवी सिंहस्तथा काली सरोषैः परिवारिताः एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषां भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेशगुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ हंसयुक्तविमानाग्रे साक्ष्यसूत्रकमण्डलुः आजाता ब्रह्मणः शक्तिर्ब्रह्माणीत्यभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिबलजा प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशार्ङ्गखड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रती तनुम् नारसिंहे नृसिंहस्य बिभ्रती सदृशं वपुः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवैन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा चक्रस्तथैव सा ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्रं मम प्रीत्याह चण्डिकाम् ततो देवी शरीरात् विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा चाह धूम्रजटिलमीशानमपराजिता दूत त्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावतिगर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रजातपातालं यदि जीवितुमिच्छथ बलावलेपात् तथ चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु वच्छिवाः पिशिते नमः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिंस्ततः साख्यातिमागता तीपि श्रुत्वा वचो देव्याः शर्वाख्यातं महासुराः अमर्षापूरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शर्षग्रष्टिवृष्टिभिः ववर्षुरुद्धतामर्षास्तान् देवीवमरारयः सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वधान् चिच्छेदलीलयात्मा तधनुर्मुक्तैर्महेषुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् खट्वाङ्गपोथितांश्चारीन् कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेपहतवीर्यान् हतौजसः ब्रह्माणी चाकरोच्छत्रून् येन येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जघानकौमारी तथा शक्त्यातिकोपना ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिता पृथ्व्यां रुधिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षतवक्षसः वाराहमूर्त्यान्यपतंश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ती महासुरान् नारसिंहे च चाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुरा शिवदूत्यभिदूषिताः पेतुः पृथिव्यां पतितांस्तांश्चखादाथ सा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणो महासुरः
युयुधे सगदापाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् कुलिशेनाहतस्याशु बहुसुस्रावशोणितम् समुत्तस्थस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाहरक्तं पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघानकौमारी वाराही च दधासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदया दैत्यः सर्वा ये वाहनत्पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्याहतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेना सञ्छतशोऽसुराः तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमा जग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राहसत्वरम् उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ती च रणे तदुत्पन्नान् महासुरान् एवमेष क्षयन् दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणा त्वया चोक्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तान् ततो देवी शूलेनाभिजघानतम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वाजघानाथ गतजा तत्र चण्डिकां न चास्या वेदनां चक्रे गदा पातोल्पिकामपि तस्याहतस्य देहात्तु बहुसुस्रावशोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता ये स्या रक्तपातान् महासुराः तांश्चखादाथ चामुण्डा बभूतस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिर्वृष्टिभिः जघान रक्तबीजन्तं चामुण्डा पीतशोणितम् सपपातमहीपृष्ठे शस्त्रसङ्घसमागतः नीरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रिदशा नृप तेषां मातृगणो जातो धनर्तासृङ्मदोद्धतः ॐ स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावृण्णिके मन्वन्तरे देवी माहात्म्ये अष्टमः मूकाम्बार्पणम् अस्तु जगज्जनन्यै श्रीसच्चिदानन्दस्वरूपिण्यै नमः ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्राम् अर्धाम्बिकेशमनिशं वपुराश्रयामि ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकारशुम्भो यत्कर्म निशुम्भश्चातिकोपनः ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामनशमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्ययासुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धन्तु मातृभिः ततो युद्धमतीवासीत् देव्याः शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिववर्षतोः चिच्छेदास्तांश्चरांस्ताभ्यां चण्डिका सशरोत्करैः ताडयामास चाङ्गेषु शस्त्रोखैरसुरेश्वरौ निशुम्भो निशुतं खड्गं जन्मचादाय सुप्रभम्
अताडयन्मूर्ध्निसिंहं देव्या वाहनमुत्तमम् ताडिते वाहने देवीश्वरप्रेणासिमुत्तमं निशुम्भस्याशु चिच्छेदचर्मचाप्यष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागताम् कोपाध्वातो निशुम्भोऽथ शूलं जग्राह दानवः आजान्तं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविद्याथ गदां सोऽपि चिक्षेपचण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशु हस्तन्तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम् सरथस्थस्तथात्युच्चैर्गृहीत परमायुधैः भुजैरष्टाभिरुदुलैर्व्याप्याशेषं बभूनभ तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्याशब्दं चापि धनुषश्चकारातीव दुस्सहम् पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना ततः सिंहो महानादैस्त्याजितेभ महामदैः पूरयामास गगनं गां तथैव दिशो दश ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः अट्टाट्टहासमशिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रे सुशुम्भः कोपं परं ययौ दुरात्मन् तिष्ठ तिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितं देवैराकाशसंस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आजान्ती वह्निकूटाभासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरम् निर्घातनिस्वनो घोरो जितवानवनीपते शुम्भमुक्तान् शरान् देवी शुम्भस्तत्प्रहितान् शरान् चिच्छेद स्वशरैरुग्रैः शतशोथसहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानतम् स तदाभिहतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजघानशरैर्देवीं कालीं केसरिणं तथा पुनश्च कृत्वा बाहूनामयुतं तनुजेश्वरः चक्रायुतेन द्विजच्छादयामाथ चण्डिकाम् ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेददेवी चक्राणि स्वशरैः सायकांश्च तान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वै हन्तुं दैत्यसैन्यसमावृतः तस्यापतत एवाशु गदाञ्चिच्छेदचण्डिका खड्गेन शितधारेण स च शूलं समाददे शूलहस्तं समाजान्तं निशुम्भममरार्दनं प्रतिविव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्निसृतोपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनवत्ततः शिरश्चिच्छेदखड्गेन ततो सापपतद्भुवि ततः सिंहश्च खादोकृतमुष्ट्राक्षुण्णशिरोधरान् असुरांस्तांस्तथा काली शिवधूती तथा परान् कौमारी शक्तिनिर्भिन्ना केचिन्नेषुर्महासुराः ब्रह्माणी मन्त्रभूतेन तोयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्यादानवाः कृताः वज्रेण चैन्द्रीहस्ताग्रविमुक्तेन तथा परे केचिद्विनेषुरसुराः केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः ॐ स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके देवी माहात्म्ये नवमः मूकाम्बार्पणम् अस्तु जगज्जनन्यै श्रीसच्चिदानन्दस्वरूपिण्यै नमः उत्तप्तहेमरुचिरां रविचन्द्रवह्निनेत्रां धनुश्चरयुतां कुशपाशशूलं रम्यैर्भुजैश्च तदतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम् ॐ ऋषिरुवाच
निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंहितं हन्यमानं बलं चैव शुम्भक्रुद्धोऽब्रवीद्वचः बलावलेपतुष्टे त्वं मातुर्गी गर्वमावह अन्यासां बलमाश्रित्य युध्यसे चातिमानिनी देव्युवाच एकैवाहं जगत्यत्र द्वितीया कापमापरा पश्यैता दुष्टमय्येव विशन्त्यो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मुरेकैवासी तदाम्बिका देव्युवाच अहं विभूत्या बहुभिरिह रूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भवान् ऋषिरुवाच ततः प्रववृते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणम् शरवर्षैः शितैः शस्त्रैः तथा चास्त्रैः सुदारुणैः तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतशो मुमुचे यान्यथाम्बिका बभञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवोग्रहुङ्कारोच्चारणादिभिः ततः शरशतैर्देवीमाच्छादयतसोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेददेवी चक्रेण तामप्यस्य करे स्थिताम् ततः खड्गमुपादाय शततन्त्रं च भानुमत् अभ्यधावततां देवीं दैत्यानामधिपेश्वरः तस्यापतत एवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैः शितैर्बाणैश्चर्मचार्ककरामलम् अश्वांश्च पातगावासरथं सारथिना सह हताश्वस्य तदा दैत्यश्छिन्नधन्वा विसारथिः जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातजावासहृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तले नोरस्य ताडयत् तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारायुधे तेन चण्डिका नियुद्धं खेतदा दैत्यश्चण्डिका च परस्परं चक्रतुः पृथवं सिद्धमुनिविस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पाट्यभ्रामजामास चिक्षेप धरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगवान् अभ्यधावत दुष्टात्मा चण्डिकानिधनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातजामास भित्त्वा शूलेन वक्षसि स गतासु पुपातोर्व्यां देवी शूलाग्रवीक्षतः चालयन् सकलां पृथ्वीं साब्धिद्वीपां सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत् स्वास्थ्यमतीवापनिर्मलं चाभवन्नभः उत्पातमेघासूल्काये प्रागासंस्ते शमं ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पादिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवर्निहते तस्मिन् गन्धर्वाललितं जगुः अपादयंस्तथैवान्ये ननुतुश्चाप्सरोगणाः ववः पुण्यास्तथा वाता सुप्रभो भूदिवाकरः ॐ स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवी वाहात्म्ये दशमः मूकाम्बार्पणम् अस्तु जगज्जनन्यै श्रीसच्चिदानन्दस्वरूपिण्यै नमः। बालरविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशाभीतिकरां प्रभुजे भुवनेशीम् ॐ ऋषिरुवाच दिव्याहते तत्र महासुरेन्द्रेसेन्द्रासुरावह्नि पुरोगमास्ताम् कात्यायिनीं तुष्टुरिष्टलाभाद्विकासिभक्त्राब्जविकासिताशाः देवि प्रपन्नार्तिहरे प्रसीद
प्रसीद मातर्जकतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवि चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयैतत् आप्यायते कृत्स्नमलङ्घ्य वीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत् का ते स्तुतिस्तव्यपरापरोक्तिः सर्वभूतायता देवि भुक्तिमुक्तिप्रदायिनि त्वं स्तुता स्तुतयैका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवि नारायणि नमोऽस्तु ते कलाकाष्ठादिरूपेण परिणामप्रदायिनि विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनि गुणाश्रये गुणमये नारायणि नमोऽस्तु ते शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तु ते हंसयुक्तविमानस्थे ब्रह्माणि रूपधारिणि कौशाम्भाषरिके देवि नारायणि नमोऽस्तु ते त्रिशूलचन्द्राहिधरे महावृषभवाहिनि माहेश्वरे स्वरूपेण नारायणि नमोऽस्तु ते मयूरकुक्कुटवृते महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणि नमोऽस्तु ते शङ्खचक्रगदाशार्ङ्गगृहीतपरमायुधे प्रसीद वैष्णवी रूपे नारायणि नमोऽस्तु ते गृहीतोग्रमहाचक्रे दंष्ट्रोद्धृतवसुन्धरे वराहरूपिणि शिवे नारायणि नमोऽस्तु ते नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तु ते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्रि नारायणि नमोऽस्तु ते शिवदूते स्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तु ते दंष्ट्राकरालवदने शिरोमालाविभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तु ते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वथे ध्रुवे महारात्रिमहामाये नारायणि नमोऽस्तु ते मेधे सरस्वतिवरे भूतिभाप्रवितामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवि दुर्गे देवि नमोऽस्तु ते एतत् ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनि नमोऽस्तु ते ज्वालाकरालमत्युग्रमशेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकालि नमोऽस्तु ते हिनस्ति दैत्यतेजांसि स्वनेनापूर्यया जगत् सा खण्डा पातु नो देवि पापेभ्यो नः सुतानिव असुरासृग्वसा पङ्कचर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वां नदा वयम् रोगानशेषानपहंसि दुष्टारुष्टातु कामान् सकलानभीष्टान् त्वमाश्रितानान्न विपन्नराणां त्वमाश्रिताख्यश्रयतां प्रयान्ति एतत्कृतं यत्कथनं त्वयाद्य धर्मद्विषान् देवि महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत् प्रकरोति कान्य विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु च कात्वदन्या मम त्वगर्तेति महान्धकारे विभ्रामयत्येतदतीव विश्वम् रक्षांसि यत्रोग्रविशाश्च नागा यत्रारजोदस्युबलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वम् विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारयसीह विश्वम् विश्वेशवन्द्या भवती भवन्ति विश्वाश्रजाये त्वयि भक्तिनम्राः देवि प्रसीद परिपालय नोरिभीतेर्नित्यं यथा सुरवधादधुनैव सद्यः पापानि सर्वजगतां प्रशमं दयासु उत्पादपाकजनितांश्च महोपसर्गान् प्रणतानां प्रसीद त्वं देवि विश्वार्तिहारिणि
त्रैलोक्यवासिनां मीड्ये लोकानां वरदा भव। देव्युवाच वरदाहं सुरगणा वरं यं मनसेच्छथ तं वृणध्वं प्रयच्छामि जगतामुपकारकं। देवावूचुः सर्वा बाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनं। देव्युवाच वैवस्वतेऽन्तरे प्राप्ते 28मे युगे शुम्भो निशुम्भश्चैवान्यावुत्पत्स्येते महासुरौ। नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी। पुनरप्यति रौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तांश्च दानवान्। भक्षयन्त्यांश्च तानुग्रान् वैप्रचित्तान् महासुरान्। रक्तादन्ता भविष्यन्ति दाडिमी कुसुमोपमाः। ततो मां देवता स्वर्गे मध्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकां। भूयश्च शतवार्षिक्यामनावृष्ट्यामनम्भसि मुनिभिः संस्मृता भूमौ सम्भविष्याम्ययो निज। ततः शतेन नेत्राणां निरीक्षिष्याम्यहं मुनीन् कीर्तयिष्यन्ति मनुजाः शताक्षीमिति मां ततः। ततोऽहमखिलं लोकमात्मदेहसमुद्भवैः भरिष्यामि सुराशाकैरावृष्टेः प्राणधारकैः। शाकम्भरीति विख्यातिं तदा यास्याम्यहं भूमि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरं। दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति। पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात्। तदा मां मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः। भीमादेवीति विख्यातं तन्मे नाम भविष्यति। यदारुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्ख्ये षट्पदं त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरं। भ्रामरीति च मां लोकास्तदा स्तोष्यन्ति सर्वतः। इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्याम्यरिसञ्चयम्। ॐ स्वस्ति। श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवीमाहात्म्ये एकादशः। मूकाम्बार्पणम् अस्तु। जगज्जनन्यै श्रीसच्चिदानन्दस्वरूपिण्यै नमः। विद्युद्दामसमप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करपालखेटविलसद्धस्ताभिरासेवितां। हस्तैश्चक्रधराशिखेटविशिखांश्चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ देव्युवाच येभिस्तवैः समान्नित्यं स्तोष्यते यः समाहितः तस्याहं सकलां बाधां शमयिष्याम्यसंशयम्। मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद्वधं शुम्भनिशुम्भयोः। अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमं। न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थानचापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनम्। शत्रुभ्यो न भयं तस्य तस्युतो वा न राजतः न शस्त्रानलतो यौघात् कदाचित् सम्भविष्यति। तस्मान्ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं महत्। उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयेन्मम। यत्रैतत्पठ्यते सम्यं नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम्। बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वं ममैतन्माहात्म्यमुच्चार्यं श्राव्यमेव च। जानता जानता वापि बलिपूजां यथा कृतां प्रतीक्षिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतम्। शरत्काले महापूजा क्रियते या च वार्षिकी
तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वाबाधाविनिर्मुक्तो धनधान्यसमन्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमञ्च युद्धेषु जायते निर्भयः पुमान् रिपवः संशयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वताम् शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोक्रासु माहात्म्यं शृणुयान्मम उपसर्गाशमं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च नृभिर्दृष्टं स्वस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकं सङ्घातभेदे च नृणां मैत्रीकरणमुत्तमम् दुर्वृत्तानाम् अशेषाणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनादेवनाशनं सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घधूपैश्च गन्धदीपैस्ततोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेणया प्रीतिर्मे क्रियते सास्मिन् सकृदुच्चरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणं तस्मिन् श्रुते वैरिगतं भयं पुंसां न जायते युष्माभिस्तुतयो याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्तु शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वावृतशून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धकतोऽपि वा आघूर्णितो वा वातेन स्थितः पूते महार्णवे पतत्सु चापि शस्त्रेषु सङ्ग्रामे भृशदारुणे सर्वाबाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्या तस्य वो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतां सर्वदेवानां तत्रैवान्तरधीयत तेऽपि देवा निरातङ्का स्वाधिकारान्यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधि जगद्विध्वंसके तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमाययोः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूपजगतः परिपालनं तयैतन्मोक्ष्यते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टारद्धिं प्रयच्छति व्याप्तं तयैतत्सकलं ब्रह्माण्डं मनुजेश्वरा महादेव्या महाकाली महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यज स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते सुता सम्पूजिता पुष्पैर्गन्धधूपादिभिस्तथा ददाति वित्तं पुत्रांश्च पतिं धर्मे तथा शुभाम् ॐ स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवी माहात्म्ये द्वादशः मूकाम्बार्पणम् अस्तु जगज्जनन्यै श्रीसच्चिदानन्दस्वरूपिण्यै नमः ॐ बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशभराभीतिर्धारयन्तीं शिवां भजे ॐ ऋषिरुवाच एतत्ते कथितं भूपदेवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी ययेदन्धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे
तामुपैहि महाराजशरणं परमेश्वरीम् आराधिता सैव नृणां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वच श्रुत्वा सुरथः स नराधिपः प्रणिपत्य महाभागं तमृषिं संशितव्रतं निर्विण्णोति ममत्वेन राज्यापहरणेन च जगाम सद्यस्तपसि स च वैश्यो महामुने सुन्दर्शनार्थमम्बाया नदीपुलिनमस्थितः स च वैश्यस्तपस्तेऽपि देवी सूक्तं परं जपन् तौ तस्मिन् पुलिने देव्याः कृत्वा मूर्तिं महीमयीम् अर्हणां चक्रतुस्तस्या पुष्पधूपाग्निदर्पणैः निराहारौ यतात्मानौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिञ्चैव निजगात्रा सृकुक्षितम् एवं समाराधयतो स्त्रिभिर्वर्षैर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राहचण्डिका देव्युवाच यत्प्रार्थ्यते त्वया भूप त्वया च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि ते। मार्कण्डेय उवाच ततो वव्रे नृपो राज्यमभिभ्रंशन्यजन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं वव्रे निर्विण्णमानसः ममेत्यहमिति प्राज्ञः सङ्गविच्युतिकारकम् देव्युवाच स्वल्पैरहोभिर्नृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपूनस्खलितं तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्मदीपाद्विवस्वतः सावर्णिको मनुर्नाम भवान् भुवि भविष्यति वैश्यवर्यत्वजायश्च वरोऽस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याजन्म समासाद्य सावर्णिर्भविता मनुः इति दत्त्वा तयोर्देवी यथाभिलषितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याजन्म समासाद्य सावर्णिर्भविता मनुः क्लीम्। स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवी माहात्म्ये त्रयोदशः मूकाम्बार्पणम् अस्तु। जगज्जनन्यै श्री सच्चिदानन्दस्वरूपिण्यै नमः। अथोत्तरन्यासाः ॐ ह्रीं हृदयाय नमः ॐ चं शिरसे स्वाहा ॐ डिं शिखायै वषट् ॐ कां कवचायुहुम् ॐ यैं नेत्रत्रयाय वौषट् ॐ ह्रीं चण्डिकायै अस्त्राय फट् ॐ खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिगायुधा अङ्गुष्ठाभ्यां नमः। ॐ शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानि स्वनेन च तर्जनीभ्यां नमः। ॐ प्राच्यां रक्षप्रतीच्यां च चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरि मध्यमाभ्यां नमः। ॐ सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि तैरक्षास्मांस्तथा भुवम् अनामिकाभ्यां नमः। ॐ खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः कनिष्ठिकाभ्यां नमः। ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तु ते करपृष्ठाभ्यां नमः। एवमेव हृदयादिन्यासं कुर्यात्। विद्युद्दामसमप्रभां मृगवति स्कन्धस्थितां भीषणां कन्याभिः करवालकेटविलसद्धस्ताभिरासेवितां हस्तैश्चक्रधरालिकेटविशिखांश्चापं गुणं तर्जिनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। अहं रुद्रेभिरित्यष्टर्चस्य सूक्तस्य वागाम्भृणी ऋषिका श्री आदिशक्तिर्देवता दृष्टुप्छन्दः द्वितीया जगति जगदम्बाप्रीतये सप्तशती पाठान्ते।
पाठे विनियोगः। ॐ अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्ये ऋतविश्वदेवैः अहं मित्रावरुणो भाविभर्म्यहमिन्द्राग्नी अहमश्विनोभा अहं सोमवाहनसं बिभर्म्यहं त्वष्टाकारमुतपूषणं भगम् अहं दधामि द्रविडं हविष्मते सुप्रावी यजमानाय संवते अहं राष्ट्रीगी सङ्गमनीवसूनां चिकितुषीगी प्रथमा यज्ञयानां तां देवाव्यधतः पुरोत्रा भूरिस्थात्रां भूर्याः वेशयन्ति मयासो गन्नमत्तिय विपश्यति यः प्राणिति ययेगीं शृणोत्युक्तम् अमन्तवो मान्तवुपक्षियन्ति श्रुतिश्रुतश्रद्धिवन्तके वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेतन्तमुग्रं कृतोऽपितं ब्रह्माणन्तं ऋषिं तं सुमेधाम् अहं रुद्राय धनुरातनोऽपि ब्रह्मद्विषेशरवेगन्तवा अहं जनाय समदं कृणोम्यहं द्यावाः पृथिवी आविवेश अहं सुवे पितरमस्य मूर्धन्मभयोनिरप्स्वा अन्तः समुद्रे ततो वितिष्ठे भुवनानि विश्वोतामून्यां वर्ष्मणोपस्पृशामि अहमेव वात इव प्रवागाम्यारभवाणा भुवनानि विश्वाः परो दिवा पर एना पृथिव्यै तावती महिना संबभूव ॐ नमो देवी महादेवी शिवायै सततं नमः नमः प्रकृति भद्रायै नियता प्रणता स्मतां रौद्रायै नमो नित्यायै गौर्यै धात्रे नमो नमः ज्योत्स्नायै चेन्द्रोपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कूर्मी नमो नमः नैरत्यै भूभृतां लक्ष्मी शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नता तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेति विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः
इन्द्रियाणामधिष्ठात्रिभूतानां चाखिलेषु या भूतेषु सदन्तस्यै व्याप्त्यै देव्यै नमो नमः क्षितिरूपेण या कृत्स्नमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरैः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः या साम्प्रतं चोद्धतदैत्यतापि तैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः इति तान्त्रिकं देवी सूक्तं सम्पूर्णम्। अस्य श्री सप्तशती रहस्यत्रयस्य ब्रह्मविष्णुरुद्रार्षयः महाकाली महालक्ष्मी महासरस्वत्यो देवताः अनुष्टुप्छन्दः नवदुर्गा महालक्ष्मीर्बीजं श्रीं शक्तिः ममाभीष्टफलसिद्धये सप्तशतीपाठान्ते जपे विनियोगः। राजोवाच भगवन्नवतारा मे चण्डिकाजास्त्वयोदिताः एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि आराध्यं यन्मया देव्याः स्वरूपं येन वै द्विज विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे ऋषिरुवाच इदं रहस्यं परमम् अनाख्येयं प्रचक्ष्यते भक्तोऽसीति न मे किञ्चित् तवा वाच्यं नराधिप सर्वस्याद्या महालक्ष्मीस्त्रिगुणा परमेश्वरे लक्ष्यालक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता बातुलिङ्गं गदां खेटं पानपात्रं च बिभ्रति नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि तप्तकाञ्चनवर्णाभा तप्तकाञ्चनभूषणा शून्यं तदखिलं स्वेन पूरयामास तेजसा शून्यं तदखिलं लोकं विलोक्य परमेश्वरी बभाररूपमपरं तमसा केवलेन हि सा भिन्नाञ्जनसङ्काश दंष्ट्राञ्चितवरानना विशाललोचना नारी बभूव तनुमध्यमा खड्गपात्रशिरःखेटैः अलङ्कृतचतुर्भुजा कबन्धहारं शिरसा बिभ्राणा हि शिरस्रजं तां प्रोवाच महालक्ष्मीस्तामसीं प्रमदोत्तमां ददामि तव नामानि यानि कर्माणि तानि ते महामाया महाकाली महामारीक्षुधा तृषा निद्रा तृष्णा चैकवीरा कालरात्रिर्दुरत्यया इमानि तव नामानि प्रतिपाद्यानि कर्मभिः एभिः कर्माणि ते ज्ञात्वा योधीते सोऽश्नुते सुखम् तामित्युक्त्वा महालक्ष्मी स्वरूपमपरं नृप सत्त्वाख्येनातिशुद्धेन गुणेनेन्दुप्रभं दधौ अक्षमालाङ्कुशधरा वीणापुस्तकधारिणी सा बभूव वरा नारी नामान्यस्यै च सा ददौ महाविद्या महावाणी भारती वाक्सरस्वती आर्या ब्राह्मी कामधेनुर्वेदगर्भा सुरेश्वरी अथोवाच महालक्ष्मीर्महाकालीं सरस्वतीं युवां जनयतां देव्यौ मिथुने स्वानुरूपदः इत्युक्त्वा ते महालक्ष्मी ससर्ज मिथुनं स्वयं हिरण्यगर्भौ रुचिरौ स्त्रीपुंसौ कमलासनौ ब्रह्मन् विधे विरञ्चेते धातरित्याह तन्नरं श्रीः पद्मे कमले लक्ष्मीत्याह माता स्त्रियञ्चतां महाकाली भारती च मिथुने सृजतः सह एतयोरपि रूपाणि नामानि च वदामि ते नीलकण्ठं रक्तबाहुं श्वेताङ्गं चन्द्रशेखरं जनयामास पुरुषं महाकालीसितां स्त्रियं सरुद्रशङ्करस्थाणुः कपर्दी च त्रिलोचनः त्रयी विद्या कामधेनुः शास्त्री भाषा स्वराक्षरा सरस्वती स्त्रियं गौरीं कृष्णं च पुरुषं नृप जनयामास नामानि तयोरपि वदामि ते विष्णुः कृष्णो हृषीकेशो वासुदेवो जनार्दनः उमा गौरी सती चण्डी सुन्दरी सुभगा शुभा एवं युवतयः सद्यः पुरुषत्वं प्रपेदिरे चक्षुष्मन्तोऽनुपश्यन्ति नेतरे तद्विदो जनाः ब्रह्मणे प्रददौ पत्नीं महालक्ष्मीर्नृपत्रयीं रुद्राय गौरीं वरदां वासुदेवाय च श्रियं स्वरया सह सम्भूय विरञ्चोण्डमजेजनत् बिभेद भगवान् रुद्रः तद्गौर्या सह वीर्यवान् अण्डमध्ये प्रधानादि कार्यजातमभून्नृप महाभूतात्मकं सर्वं जगत्स्थावरजङ्गमं पुपोषपालयामास तल्लक्ष्म्या सह केशवः
महालक्ष्मीरेवमज राजन् सर्वेश्वरी निराकारा च साकारा सैव नानाविधानुभृत् तापान्तरे निरूप्येषा नाम्ना वान्येन केनचित् इति मार्कण्डेयपुराणे प्राधानिकं रहस्यम्। ऋषिरुवाच त्रिगुणातामसी देवी सात्वकीया त्वयोदिता सा शर्वा चण्डिका दुर्गा भद्रा भगवतीर्यते योगनिद्रा हरेरुक्ता महाकाली तमो गुणा मधुकैटभनाशार्थं यान्तुष्टा वाम्बुजासनः दशवक्त्रा दशभुजा दशपादाञ्जनप्रभा विशालया राजमाना त्रिंशल्लोचनमालया स्फुरद्दशनदौष्ट्रा सा भीमरूपा विभूमिप रूपसौभाग्यकान्तीनां सा प्रतिष्ठा महाश्रियम्। खड्गबाणकदाशूलशङ्खचक्रभुचुण्डिभृत् परिखं कार्मुकं शीर्षं निश्चोदद्रुधिरं दधौ एषा सा वैष्णवी माया महाकाली दुरत्यया आराधिता वशीकुर्यात् पूजा कर्तुश्चराचरं सर्वदेवशरीरेभ्यो याविर्भूतामितप्रभा त्रिगुणा सा महालक्ष्मी साक्षान् महिषमर्दिनी श्वेताननानीलभुजा सुश्वेतस्तरमण्डला रक्तमध्या रक्तपादा रक्तजङ्घोरुन्मदा सुचित्रजघना चित्रमाल्याम्बरविभूषणा चित्रानुलेपना कान्तिरूपसौभाग्यशालिनी अष्टादशभुजा पूज्या सा सहस्रभुजा सती आयुधां यत्र वक्ष्यन्ते दक्षिणाथः करक्रमात् अक्षमाला च कमलं बाणोऽसि कुलिशं गदा चक्रं त्रिशूलं परशुः शङ्खो घण्टा च पाशकः शक्तिर्दण्डश्चर्मचापं पानपात्रं कमण्डलुः अलङ्कृतभुजामेभिरायुधैः कमलासनां सर्वदेवमयीमीशां महालक्ष्मीमिमां नृपा पूजयेत् सर्वलोकानां सदेवानां प्रभुर्भवेत् गौरीदेहात् समुद्भूता या सत्त्वैकगुणाश्रया साक्षात् सरस्वती प्रोक्ता शुम्भासुरनिवर्गिणी तथौ चाष्टभुजा बाणान् मुसलं शूलचक्रभृत् शङ्खं घण्टां लाङ्गलं च कार्मुकं वसुधाधिप एषा सम्पूजिता भक्त्या सर्वज्ञत्वं प्रयच्छति निशुम्भमथिनी देवी शुम्भासुरनिबर्हिणी इत्युक्तानि स्वरूपाणि मूर्तीनां तव पार्थिव उपासनं जगन्मातुः पृथगासां निशामया महालक्ष्मीर्यदा पूज्या महाकाली सरस्वती दक्षिणोत्तरयोः पूज्ये पृष्ठतो मिथुनत्रयम् विरञ्चिस्वरया मध्ये रुद्रो गौर्या च दक्षिणे वामे लक्ष्म्या ऋषिकेशः पुरतो देवतात्रयम् अष्टादशभुजा मध्ये वामे चास्या दशानना दक्षिणेऽष्टभुजा लक्ष्मीः महतीति समर्चयेत् अष्टादशभुजा चैषा यदा पूज्या नराधिपा दशानना चाष्टभुजा दक्षिणोत्तरयोस्तदा कालमृत्यु च सम्पूज्यौ सर्वारिष्टप्रशान्तये यदा चाष्टभुजा पूज्या शुम्भासुरनिबर्हिणी तवास्याः शक्तयः पूज्याः तदा रुद्रविनायकौ नमो देव्या इति स्तोत्रैः महालक्ष्मीं समर्चयेत् अवतारत्रयार्चायां स्तोत्रमन्त्रास्तदाश्रयाः अष्टादशभुजा चैषा पूज्या महिषमर्दिनी महालक्ष्मीर्महाकाली सैव प्रोक्ता सरस्वती ईश्वरी पुण्यपापानां सर्वलोकमहेश्वरी महिषान्तकरी येन पूजिता स जगत्प्रभुः पूजयेज्जगतां धात्रीं चण्डिकां भक्तवत्सलाम् अर्घादिभिः अलङ्कारैः गन्धपुष्पैः तथोत्तमैः धूपैः दीपैश्च नैवेद्यैः नानाभक्ष्यसमन्वितैः रुधिराक्तेन बलिना मांसेन सुरया नृप प्रणामाचमनीयेन चन्दनेन सुगन्धिना सकर्पूरैश्च ताम्बूलैः भक्तिभावसमन्वितैः वामभागे कृतो देव्याः छिन्नशीर्षं महासुरं पूजयेन्महिषं येन प्राप्तं सायुज्यमीशया दक्षिणे पुरतः सिंहं समग्रं धर्ममीश्वरं वाहनं पूजयेत् देव्या धृतं येन चराचरं ततः कृताञ्जलिर्भूत्वा स्तुवीत चरितैर्मयैः एकेन वा मध्यमेन नैकेनेतरयोरिह चरितार्थं तु न जपेत् जपन् छिद्रमवाप्नुयात् स्तोत्रमन्त्रैः स्तुवीते मां यदि वा जगदम्बिकाम् प्रदक्षिणनमस्कारान् कृत्वा मूर्ध्नि कृताञ्जलिः क्षमापये जगद्धात्रीं
मुहुर्मुहुरतन्द्रितः प्रतिश्लोकञ्च जुहुजात् पायसं तिलसर्पिषा जुहुजास्तोत्रमन्त्रैर्वा चण्डिकायै शुभं हविः नमो नमः पदैर्देवीं पूजयेत् सुसमाहितः प्रयतः प्राञ्जलिः प्रह्वः प्राणानारोप्य चात्मनि सुचिरं भावयेद्देवीं चण्डिकां तन्मयो भवेत् एवं यः पूजयेत् भक्त्या प्रत्यहं परमेश्वरीं भुक्त्वा भोगान्यथा कामं देवी सायुज्यमाप्नुयात् यो न पूजयते नित्यं चण्डिकां भक्तवत्सलां भस्मीकृत्यास्य पुण्यानि निर्दहेत् परमेश्वरी तस्मात् पूजय भूपाल सर्वलोकमहेश्वरीं यथोक्तेन विधानेन चण्डिकां सुखवाप्स्यसि। मार्कण्डेयपुराणे वैकृतिकं रहस्यं सम्पूर्णम्। ऋषिरुवाच नन्दा भगवती नाम या भविष्यति नन्दजा सा स्तुता पूजिता ध्याता वशीकुर्याज्जगत्त्रयम् कनकोत्तमकान्तिः सा सुकान्तिकनकाम्बरा देवी कनकवर्णाभा कनकोत्तमभूषणा कमलाङ्कुशपाशाब्जैः अलङ्कृतचतुर्भुजा इन्दिरा कमला लक्ष्मीः सा श्रीरुक्माम्बुजासना या रक्तदन्तिका नाम देवी प्रोक्ता मया नघ तस्या स्वरूपं वक्ष्यामि शृणु सर्वभयापहं रक्ताम्बरा रक्तवर्णा रक्तसर्वाङ्गभूषणा रक्तायुधा रक्तनेत्रा रक्तकेशातिभीषणा रक्ततीक्ष्णनखा रक्तदशना रक्तदंष्ट्रिका पतिं नारी वानुरक्ता देवी भक्तं भजेज्जनं वसुधेव विशाला सा सुमेरुयुगलस्तनी दीर्घौ लम्बौ अतिस्थूलौ तावतीव मनोहरौ कर्कशावति कान्तौ तौ सर्वानन्दपयोनिधि भक्तान् सम्पायये देवी सर्वकामदुःखौ स्तनौ खड्गपात्रञ्च मुसलं लाङ्गलञ्च बिभर्ति सा आख्याता रक्तचामुण्डा देवी योगेश्वरीति च अनया व्याप्तमखिलं जगतस्थावरजङ्गमम् इमां यः पूजयेद्भक्त्या स व्याप्नोति चराचरम् अधीतेय इमं नित्यं रक्तदन्त्यावपुस्तवं तं सा परिचरेत् देवी पतिं प्रियमिवाङ्गना शाकम्भरी नीलवर्णा नीलोत्पलविलोचना गम्भीरनाभिस्त्रिबली विभूषिततनूदरी सुकर्कशसमोत्तुङ्गवृत्तपीनघनस्तनी मुष्टिं शिलीमुखैः पूर्णं कमलं कमलालया पुष्पपल्लवमूलादिफलाढ्यं शाकसञ्चयं काम्यानन्तरसैर्युक्तं क्षुत्रन्मृत्युजरापकं कार्मुकञ्च स्फुरत्कान्तिबिभर्ति परमेश्वरी शाकम्भरी शताक्षी स्यात् सैव दुर्गा प्रकीर्तिता शाकम्भरीं स्तुवन् ध्यायन् जपन् सम्पूजयन्नमन् अक्षय्यमश्नुते शीघ्रम् अन्नपानादिसर्वशः भीमापि नीलवर्णा सा दंष्ट्रा दशनभासुरा विशाललोचना नारी वृत्तपीनघनस्तनी चन्द्रहासञ्च डमरुं शिरः पात्रञ्च बिभ्रति एकवीराकालरात्रिः सैवोक्ता कामदा स्तुता तेजोमण्डलदुर्धर्षा भ्रामरी चित्रकान्तिभृत् चित्रभ्रमरसङ्कासा महामारीति गीयते इत्येता मूर्तयो देव्या व्याख्याता वसुधादिव जगन्मातुश्चण्डिकायाः कीर्तिताः कामधेनवः इदं रहस्यं परमं न वाच्यं यस्य कस्यचित् व्याख्यानं दिव्यमूर्तीनाम् अधीष्वावाहितः स्वयं देव्या ध्यानं तवाख्यातं गुह्यात् गुह्यतरं महत् तस्मात् सर्वप्रयत्नेन सर्वकामफलप्रदम् ॐ स्वस्ति मार्कण्डेयपुराणे खिलांशे मूर्तिरहस्यं सम्पूर्णम्। कामेश्वरि जगन्मातः सच्चिदानन्दविग्रहे गृहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरि अपराधशतं कृत्वा जगदम्बीति चोच्चरे यांगतिं समवाप्नोति न तां ब्रह्मादयः सुराः सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीमनुकम्प्योऽहं यथेच्छसि तथा कुरु गुह्यातिगुह्यगोप्त्री त्वं ऋगाढास्मत्कृतं जपं सिद्धिर्भवतु मे देवी
त्वत्प्रसादात् सुरेश्वरी अनायासेन मरणं विना दैन्येन जीवनम् अन्ते त्वदीयसायुज्यं देहि मे जगदीश्वरि मत्समः पातकी नास्ति पापघ्नी त्वत्समानहि एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु।